श्रीनृसिंहऋणमोचनस्तोत्रम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं देवकार्यसिद्ध्यर्थं सबस्तम्भं समुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितं वामाङ्गं भक्ताम्नावरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्तरालादरं शङ्खं गदाचक्रयुधधरं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं वरदं मनुवाञ्छितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेनाहतं दारिद्र्यं बन्धमोचनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं धनकोशपरिपूर्तये श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहपीडानाशं कुरुते मङ्गलं शुभं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदाङ्गयज्ञेशं रुद्रब्रह्मादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये व्याधिदुःखं परिहारं समूलशत्रुनिखन्दनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये विद्याविजयदायकं पुत्रपौत्रादिवर्धनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये भुक्तिमुक्तिप्रदायकं सर्वसिद्धिकरनृणां श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं यः पठेत् इदं नित्यं सङ्कटमुक्तये अरुणिविजयी नित्यं धनं शीघ्रं मा उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं देवकार्यसिद्ध्यर्थं सबस्तम्भं समुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितं वामाङ्गं भक्ताम्नावरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्तरालादरं शङ्खं गदाचक्रयुधधरं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं वरदं मनुवाञ्छितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेनाहतं दारिद्र्यं बन्धमोचनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं धनकोशपरिपूर्तये श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहपीडानाशं कुरुते मङ्गलं शुभं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदाङ्गयज्ञेशं रुद्रब्रह्मादिवन्दितं
श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये व्याधिदुःखं परिहारं समूलशत्रुनिखन्दनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये विद्याविजयदायकं पुत्रपौत्रादिवर्धनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये भुक्तिमुक्तिप्रदायकं सर्वसिद्धिकरनृणां श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं यः पठेत् इदं नित्यं सङ्कटमुक्तये अरुणिविजयी नित्यं धनं शीघ्रं मा उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं देवकार्यसिद्ध्यर्थं सभस्तम्भं समुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितं वामाङ्गं भक्ताम्नावरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्तरालादरं शङ्खं गदाचक्रयुधधरं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं वरदं मनोवाञ्छितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेनाहतं दारिद्र्यं बन्धमोचनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं धनकोशपरिपूर्तये श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहपीडानाशं कुरुते मङ्गलं शुभं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदाङ्गयज्ञेशं रुद्रब्रह्मादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये व्याधिदुःखं परिहारं समूलशत्रुनिखन्दनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये विद्याविजयदायकं पुत्रपौत्रादिवर्धनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये भुक्तिमुक्तिप्रदायकं सर्वसिद्धिकरनृणां श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं यः पठेत् इदं नित्यं सङ्कटमुक्तये अरुणिविजयी नित्यं धनं शीघ्रं मा उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं देवकार्यसिद्ध्यर्थं सभस्तम्भं समुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितं वामाङ्गं भक्ताम्नावरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्तरालादरं शङ्खं गदाचक्रयुधधरं श्रीनृसिंहं महावीरं
नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं वरदं मनोवाञ्छितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेनाहतं दारिद्र्यं बन्धमोचनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं धनकोशपरिपूर्तये श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहपीडानाशं कुरुते मङ्गलं शुभं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदाङ्गयज्ञेशं रुद्रब्रह्मादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये व्याधिदुःखं परिहारं समूलशत्रुनिखन्दनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये विद्याविजयदायकं पुत्रपौत्रादिवर्धनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये भुक्तिमुक्तिप्रदायकं सर्वसिद्धिकरनृणां श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं यः पठेत् इदं नित्यं सङ्कटमुक्तये अरुणिविजयी नित्यं धनं शीघ्रं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्यु नमाम्यहं देवकार्यसिद्ध्यर्थं सभस्तम्भं समुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितं वामाङ्गं भक्ताम्नावरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्तरालादरं शङ्खं गदाचक्रयुधधरं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं वरदं मनोवाञ्छितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेनाहतं दारिद्र्यं बन्धमोचनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं धनकोशपरिपूर्तये श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहपीडानाशं कुरुते मङ्गलं शुभं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदाङ्गयज्ञेशं रुद्रब्रह्मादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये व्याधिदुःखं परिहारं समूलशत्रुनिखन्दनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये विद्याविजयदायकं पुत्रपौत्रादिवर्धनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये भुक्तिमुक्तिप्रदायकं सर्वसिद्धिकरनृणां श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं
यः पठेत् इदं नित्यं सङ्कटमुक्तये अरुणि विजयी नित्यं धनं शीघ्रं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं देवकार्यसिद्ध्यर्थं सभस्तम्भं समुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितं वामाङ्गं भक्ताम्नावरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्तरालादरं शङ्खं गदाचक्रयुधधरं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं वरदं मनुवाञ्छितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेनाहतं दारिद्र्यं बन्धमोचनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं धनकोशपरिपूर्तये श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहपीडानाशं कुरुते मङ्गलं शुभं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदाङ्गयज्ञेशं रुद्रब्रह्मादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये व्याधिदुःखं परिहारं समूलशत्रुनिखन्दनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये विद्याविजयदायकं पुत्रपौत्रादिवर्धनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये भुक्तिमुक्तिप्रदायकं सर्वसिद्धिकरनृणां श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं यः पठेत् इदं नित्यं सङ्कटमुक्तये अरुणि विजयी नित्यं धनं शीघ्रं उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं देवकार्यसिद्ध्यर्थं सभस्तम्भं समुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितं वामाङ्गं भक्ताम्नावरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये अन्तरालादरं शङ्खं गदाचक्रयुधधरं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं वरदं मनुवाञ्छितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेनाहतं दारिद्र्यं बन्धमोचनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं धनकोशपरिपूर्तये श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहपीडानाशं कुरुते मङ्गलं शुभं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदाङ्गयज्ञेशं
रुद्रब्रह्मादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये व्याधिदुःखं परिहारं समूलशत्रुनिखन्दनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये विद्याविजयदायकं पुत्रपौत्रादिवर्धनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये भुक्तिमुक्तिप्रदायकं सर्वसिद्धिकरनृणां श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं यः पठेत् इदं नित्यं सङ्कटमुक्तये अरुणिविजयी नित्यं धनं शीघ्रं मा